नमस्काराः मित्राणि। सिद्धान्तकौमुद्याः द्वादिपाठे भवतां सर्वेषां श्रोतॄणां हार्दिकं स्वागतम् अस्ति। विगते पाठे भारद्वाज नियमं व्याख्याय अजधातोः अजिर्व्यघयपोः इति सूत्रेण लिटि लकारे वि इति आदेशे कृते मध्यम पुरुषैकवचने सिपः थलि तस्य भारद्वाज नियमेन इड विकल्पे जाते इट पक्षे विवयिथ इति रूपं साधितम्। इड अभाव पक्षे विवेथ इति रूपम् उक्तम्। स्मरन्ति भवन्तः अजेर्व्यघयपोः इति सूत्रे वार्तिकम् अस्ति वलादा वार्धधातुके वेश्यते। अजेः स्थाने वि इति यः आदेशः स वलादौ आर्धधातुके विकल्पे न भवति। इडभाव पक्षे थ इति वलाद्यार्धातुकं वर्तते। अतः थ विषये अजेः स्थाने वि आदेशः विकल्पे न भवति। वि आदेशाभाव पक्षे अज धातोः रूपं भविष्यति। मध्यम पुरुषैकवचने किम आजिथ। अज धातोः लिटि मध्यम पुरुषैकवचने सिपि सिपः थलि अज थ अजेर्व्यघयपोः इति सूत्रेण प्राप्तः यः वि आदेशः स अजात् बलादा वार्धातुके वेश्यते इति वार्तिकेन बलाद्यार्धातुक विषये विकल्प्यते। वि इत्यादेशाभावे अज थ इत्यत्र धातोर द्वित्वे अज अज थ हलादिशेषे अज थ अभ्यासे अकारस्य अत आदेः इति दीर्घे आ अज थ आकारस्य अकारेण सह सवर्ण दीर्घे आज थ थस्य इडागमे। अज धातु तो उदात्तः सेट वर्तते तस्य इडागमे आजिथ इति रूपं भवति। तेन थलि रूपत्रयं जातम्। वि आदेश पक्षे तस्य भारद्वाज नियमेन इडागमे विवयिथ इडागमा भावे विवेथ वि इत्यादेशा भावे आजिथ। अन्यानि सर्वाणि रूपाणि तु उक्तानि एव। अग्रे लुटि लकारे लुटि विषये अपि अजेर्व्यघयपोः इति सूत्रेण अजेः स्थाने वि इति आदेशो भवति। तत्र बलादा वार्धातुके वेश्यते इति विकल्पे न भवति। यतोहि लुटि तासः यः इडागमः प्राप्तः आर्धातुकस्य बलादेः इति तस्य तु एकाच उपदेशेनुदात्तात् इति निषेधो भवति। वि धातुः उपदेशे एकाच अनुदात्तो वर्तते। अजन्तेषु ये परिगणिताः उदात्ताः ऊद्रिदन्त इत्यादि कारिकया तद् बहिर्भूतः अयं वि। अतः अनुदात्तः अनिट् वर्तते। इकारान्तेषु तु द्वौ एव धातु उदात्तौ सेट् कौ वर्तेते। कौ शीङ् डीङ् इत्येतौ। अनुदात्तत्वात् एकाच उपदेशेनुदात्तात् इति इटः निषेधे। लुटि लकारे किं रूपं भवति?
वि इत्यादेश पक्षे वेता तासी परे धातोः इकारस्य सार्वधातुकार्धधातुकयोः इति गुणो भवति इकारस्य एकारः तेन वि इत्यादेश पक्षे रूपाणि भवन्ति लुटि वेता वेतारौ वेतारः वेतासि वेतास्थः वेतास्थः वेतास्मि वेतास्वः वेतास्मः वि इति आदेशाभावे अज धातोः सेट्कत्वात् आर्धातुकस्येद् बलादेः इत्यनेन तासाः इडागमे रूपाणि भवन्ति अजिता अजितारौ अजितारः अजितासि अजितास्थः अजितास्थः अजितास्मि अजितास्वः अजितास्मः एवमेव लिटि अपि तत्रापि वि आदेशो भवति विकल्पेन वलादा वार्धातुके वेश्यते इति वार्तिकोक्त्या अतः वि आदेश पक्षे स्य प्रत्ययस्य इटः एकाच उपदेशेन उदात्तात् इति निषेधे धातोर्गुणे स्य प्रत्ययावयवस्य सकारस्य आदेश प्रत्यययोः इति षत्वे मूर्धन्यादेशे रूपाणि भवन्ति वेश्यति वेश्यतः वेश्यन्ति वेश्यसि वेश्यतः वेश्यथ वेश्यामि वेश्यावः वेश्यामः वि इति आदेशाभावे अज धातोः स्य प्रत्ययस्य इडागमे रूपाणि भवन्ति अजिष्यति अजिष्यतः अजिष्यन्ति अजिष्यसि अजिष्यतः अजिष्यत अजिष्यामि अजिष्यावः अजिष्यामः लोटि लकारे वि आदेशो न भवति लोट तो सार्वधातुक लकारो वर्तते वि आदेशो भवति आर्धातुक विषये अतः तत्र अज धातोः एव एकमेव रूपं भवति अजतु अजतात् अजताम् अजन्तु अज अजतात् अजतम् अजत अजानि अजाव अजाम एवमेव लङि अपि सार्वधातुकत्वात् वि आदेशो न भवति तत्र धातोः अजादित्वात् अडागमं बाधित्वा आडागमो भवति आडजादीनाम् इति आटश्च इति आटः आकारस्य धातोः अकारस्य च वृद्धिर्भवति एकादेशः आकारः अतः लङि रूपाणि भवन्ति आजत् आजताम् आजन् आजः आजतम् आजत आजम् आजाव आजाम विधिलिंग अपि सार्वधातुकं तत्रापि वि आदेशो न भवति अतः तत्र रूपाणि भवन्ति अजेत् अजेताम् अजेयुः अजेः अजेतम् अजेत अजेयम् अजेव अजेम आशीर्लिंग अर्धातुकम् अस्ति लिंगाशीषि आशीषि लिंगस्तिंग आर्धधातुक संज्ञः स्यात् अतः आशीर्लिंग विषये अजेः स्थाने वि इति आदेशो भवति स च नित्यमेव भवति अतो हि अत्र वलादित्वं नास्ति लिंगादेशस्य तिङः यासुडागमो भवति यासुटः यकारः वल् नास्ति वल् बहिर्भूतः यकारः वर्तते यकारात् परः वकारः अस्ति यतः वल् प्रत्याहारः आरभ्यते अय वरट् वलि यकारः अन्तर्हितो नास्ति अतः वलादित्वाभावात् वलादा वार्धातुके वेष्यते इति वार्तिकस्य प्रवृत्तिरत्र नास्ति अतः नित्यमेव वि आदेशो भवति तेन एकमेव रूपं भवति वियात् वियास्तां वियासुः वियात् वियास्तं वियास्त वियासं वियास्व वियास्म यासुतः कित्वात् धातोः गुणो न भवति
सार्वधातुकार्धातुकयोः इति प्राप्तस्य किङ् इति च इति निषेधात्। लुङि लुङि लकारे चलेः सिज् आदेशो भवति। सिज् वलाद्यार्धातुकम् अस्ति, अतः तद् विषये अजेः स्थाने वि आदेशः विकल्पेन भवति। अत्र प्रवर्तते वलादा वार्धातुके वेश्यते इति वार्तिकम्। अतः वि आदेश पक्षे रूपाणि उच्यन्ते। अज धातोः लुङि लकारे आर्धातुक विषये अजेः स्थाने अजेर् व्यघयपोः इति वि इत्यादेशे वलादा वार्धातुके वेश्यते इति वार्तिकेन विकल्पेन वि आदेश पक्षे अडागमे लुङ् लङ् दृङ् फडुदात्तः लुङः स्थाने इति वादेशे प्रथम पुरुषैकवचने चिलिलुङि इति चिलौ तस्य स्थाने चिलेः सिच् इति सिजादेशे सिचः वलाद्यार्धातुकत्वात् आर्धातुकस्य वलादेः इति इडागमे प्राप्ते तस्य एका च उपदेशे नुदात्तात् इति सूत्रेण निषेधे। इडागम निषेधे कृते सति रूपमस्ति अ वि ति ते इकारस्य इतश्च इति लोपे तकारस्य अप्रिक्त संज्ञायाम् अस्ति जो प्रिक्ते इति इडागमे अ वि स इ त इति रूपे जाते। भि इत्यस्य धातोः सार्वधातुकार्धातुकयोः इत्यनेन गुणे प्राप्ते तं गुणं बाधित्वा अत्र वृद्धिः विधीयते। वृद्ध्यर्थं सूत्रमस्ति। सूत्रम् उपस्थाप्यते सिचि वृद्धिः परस्मैपदेषु। त्रीणि पदानि सन्ति। सिचि सप्तम्येकवचनं, वृद्धिः प्रथमैकवचनं, परस्मैपदेषु सप्तमी बहुवचनम्। वृद्धिः इति पदश्रवणात् इको गुण वृद्धि इति परिभाषा उपतिष्ठते। तया परिभाषया अत्र इकः इति षष्ठ्यन्तस्य पदस्य उपस्थितिः कार्यते। यतो हि पदोपस्थापिका सा परिभाषा। गुणवृद्धि शब्दाभ्यां यत्र गुणवृद्धि विधीयेते तत्र इकः इति षष्ठ्यन्तं पदम् उपतिष्ठते। तत्र वृद्धि शब्देन वृद्धेर्विधानम् अस्ति, अतः परिभाषया षष्ठ्यन्तम् इकः इति पदम् उपस्थाप्यते। तत् उपस्थितम् इकः इति पदम् अधिकृतस्य अंगस्य इति षष्ठ्यन्त पदस्य विशेषणम्। अंगस्य इत्यस्य अधिकारो वर्तते। अंगस्य इति विशेष्यम्, इकः इति तद् विशेषणम्। विशेषणे तदन्त विधिर्भवति। तदन्त विधिना अर्थो जायते इगन्तस्य अंगस्य। किं भवति इगन्तस्य अंगस्य? वृद्धिः। वृद्धिर्भवति। कुत्र भवति वृद्धिः? परस्मैपदेषु सिचि। इगन्तस्य अंगस्य वृद्धिर्भवति सिचि परे। यदि तस्मात् सिचः परः यः प्रत्ययः स परस्मैपद संज्ञकः स्यात्। आत्मनेपद संज्ञके प्रत्यये परे न भवति। आत्मनेपदे वृद्धिर्न भवति, परस्मैपदे एव वृद्धिर्भवति। सूत्रस्य अर्थः कः संजातः? इगन्तस्य अंगस्य वृद्धिः स्यात् परस्मैपद परे सिचि। सूत्रार्थं घटयतु। किमस्ति? रूपम् अ वि स इ त। अत्र परस्मैपद परकः सिच वर्तते। परस्मैपदम् अस्ति तिप्।
तत्परकः सिच वर्तते सकारः तस्मिन् परे इगन्तम् अंगम अस्ति अवि तस्य इगन्तस्य अंगस्य अनेन सूत्रेण वृद्धिर्भवति अलोन्त्यस्य इति परिभाषया अन्त्यस्य भवति अन्त्यः अस्ति ईकारः तस्य वृद्धिर्भवति ऐकारः आन्तरतम्यात् ईकारस्य स्थाने तालव्यस्य स्थाने तालव्यः ऐकारः भवति वृद्धिः ईकारस्य ऐकारे वृद्धौ जाते किं रूपं भवति अवै स ईत सम्मिलने अवैसीत सिचः सकारस्य प्रत्ययावयवत्वात् आदेश प्रत्यययोः इति मूर्धन्यादेशे शकारादेशे रूपं जातम् अवैषीत् एवं च लुङि रूपाणि भवन्ति अवैषीत् अवैष्टाम् अवैषुः अवैषी अवैष्टम् अवैष्ट अवैषम् अवैष्व अवैष्मा सिचः वलाद्यार्धातुकत्वात् द्विज विषये वि आदेशो विकल्पेन भवति वलादावार्धातुके वेश्यते इति वार्तिकेन वि इति आदेशाभावे रूपं भवति अज धातोः आजीत् अज धातुस्तु सेट् वर्तते अतः अज धातोः परस्य सिचः अपि इडागमो भवति आर्धातुकस्येद् बलादेः इत्यनेन ते इकारस्य लोपे तकारस्य अप्रिक्त ईडागमोऽपि भवति इट इति सिचः सकार लोपो भवति इटः इकारस्य ईटश्च ईकारस्य द्वयोः स्थाने सवर्ण दीर्घ एकादेशो भवति धातोः अज धातोः अजादित्वात् आडजादीनाम् इति आडागमो भवति आ अज ई त इति रूपमस्ति आटः आकारस्य धातोः अकारस्य च आटश्च इति वृद्धिर्भवति आकारः तर्हि रूपं जातम् आज ई त सम्मेलने आजीत् एवं च वि इत्यादेशाभावे अज धातोः लुङि रूपाणि भवन्ति आजीत् आजिष्टाम् आजिषुः आजीः आजिष्टम् आजिष्ट आजिषम् आजिष्व आजिष्म एवमेव लृङि अपि वि आदेशः विकल्पेन भवति तत्र स्यः प्रत्ययो भवति स च वलाद्यार्धातुक संज्ञकः तद्विषये वि आदेशः विकल्पेन भवति वि आदेश पक्षे रूपाणि भवन्ति अवेश्यत् अवेश्यताम् अवेश्यन् अवेश्यः अवेश्यतम् अवेश्यत अवेश्यम् अवेश्याव अवेश्याम वि आदेशाभावे अज धातोः रूपाणि आजिष्यत् आजिष्यताम् आजिष्यन् आजिष्यः आजिष्यतम् आजिष्यत आजिष्यम् आजिष्याव आजिष्याम एवञ्च अज धातोः रूपाणि सर्वाणि जातानि अस्मादेव धातोः अज शब्दः सिद्ध्यति अजः अजा श्रित विवक्षायां टापि अजा अजाद्यतश्टाप् इत्यनेन टापि प्रत्यये कृते अजा इति भवति तर्हि अग्रे पठितव्यम् अज धातोः अग्रे धातुः वर्तते तेज धातुः पालने पालने अर्थे तेज धातुः वर्तते तेज पत्ता अपि भवति तेज पत्रं तत्पत्रमपि शरीरं पालयति व्याधीन् दूरीकरोति रोगान् मोचयति शरीरात् बहिष्करोति
अतएव तेजः इत्युच्यते। कल्पयितुं शक्यते, मंतुं शक्यते एवं तेज पालने। यह पालयति सः तेजः इत्युच्यते। तेजति इति तेजः। तेज पालने अयं धातुः परस्मैपदी वर्तते। लटि तिपि शपि अन्यत् किमपि कार्यं नास्ति। रूपाणि भवन्ति। लटि तेजति तेजतः तेजन्ति, तेजसि तेजथः तेजथः, तेजामि तेजावः तेजामः। लिटि तितेज तितेजतुः तितेजुः, तितेजिथ तितेजथुः तितेज, तितेज तितेजिव तितेजिव। लुटि तेजिता तेजितारौ तेजितारः, तेजितासि तेजितास्थः तेजितास्थः, तेजितास्मि तेजितास्वः तेजितास्मः। लिटि तेजिष्यति तेजिष्यतः तेजिष्यन्ति, तेजिष्यसि तेजिष्यथः तेजिष्यतः, तेजिष्यामि तेजिष्यावः तेजिष्यामः। लोटि तेजतु तेजतात् तेजतां तेजन्तु, तेज तेजतात् तेजतं तेजत, तेजानि तेजाव तेजाम। लङि अतेजत् अतेजताम् अतेजन् अतेजः अतेजतम् अतेजत, अतेजम् अतेजाव अतेजाम। विधिलिंगी तेजेत् तेजेतां तेजेयुः, तेजेः तेजेतं तेजेत, तेजेयं तेजेव तेजेम। आशीर्लिंगी तेज्यात् तेज्यास्तां तेज्यासुः, तेज्याः तेज्यास्तं तेज्यास्त, तेज्यासं तेज्यास्व तेज्यास्मा। लुङि अतेजीत अतेजिष्टाम अतेजिषुः, अतेजीहि अतेजिष्टम अतेजिष्ट, अतेजिषम अतेजिष्व अतेजिष्मा। नृङि अतेजिष्यत् अतेजिष्यताम् अतेजिष्यन्, अतेजिष्यः अतेजिष्यतम् अतेजिष्यत, अतेजिष्यम् अतेजिष्याव अतेजिष्यामा। खज मंथे मंथे मंथने खज धातुः वर्तते। लटि तिपि शपि सम्मेलने खजति इति रूपम्। खजति खजतः खजन्ति, खजसि खजथः खजथा, खजामि खजावः खजामः। खाजा इति यत् मिष्टान्नं भवति, खाजा तद्रूपम् अपि अस्मात् धातोः निर्गतं स्यात्। खाजा तत्रापि बहुमन्थनं भवति। खाजा मिष्टान्ने बहु पर्तानि भवन्ति। बारं बेलनया मन्थनं क्रियते तत्र। लिटि खज धातुः लिटि रूपाणि चखाज चखजतु चखजुः, चखजिथ चखजथुः चखज, चखाज चखज चखजिव चखजिम। हेत्वाभ्यास लोपौ अत्र न भवतः। कुतः? यतोहि लिन निमित्तम् आदेशादिकम् अत्र भवति। अभ्यासे खकारस्य किं भवति? पूर्वं कुहोश्चुः इति चुत्वं भवति छकारः। तदनन्तरं छकारस्य अभ्यासे चर्च इति जस्त्वं भवति जकारः। अतएव हेत्वाभ्यासलोपौ न भवतः। यद्यपि असंयुक्त हल मध्यस्थः अत्र अकारः वर्तते,
परंतु लिटि निमित्तादेशस्य जातत्वात्। लुटि खजिता खजितारौ खजितारः खजितासि खजितास्थः खजितास्थ खजितास्मि खजितास्वः खजितास्मः। लृटि खजिष्यति खजिष्यतः खजिष्यन्ति खजिष्यसि खजिष्यथः खजिष्यतः खजिष्यामि खजिष्यावः खजिष्यामः। लोटि खजतु खजतात् खजतां खजन्तु खज खजतात् खजतं खजत खजानि खजाव खजाम। लङि अखजत अखजताम अखजन अखजः अखजतम अखजत अखजम अखजाव अखजाम। विधिलिङि खजेत खजेताम खजेयुः खजेः खजेतम खजेत खजेयम खजेव खजेम। आशीर्लिङि खज्यात् खज्यास्तां खज्यासु खज्याः खज्यास्तं खज्यास्त खज्यासं खज्यास्व खज्यास्म। लुङि अखाजीत अखाजिष्टाम अखाजिषु अखाजीः अखाजिष्टम अखाजिष्ट अखाजिषम अखाजिष्व अखाजिष्म। अतो हलादिर् लघो इति लघो अकारस्य वृद्धि विकल्पेन भवति। वृद्ध्यभावे अखजीत अखजिष्टाम अखजिषु अखजीः अखजिष्टम अखजिष्ट अखजिषम अखजिष्व अखजिष्म। लृङि अखजिष्यत् अखजिष्यताम अखजिष्यन् अखजिष्यः अखजिष्यतम अखजिष्यत अखजिष्यम अखजिष्याव अखजिष्याम। अग्रे खजि गति वैकल्ये गति विकलतायां वर्तते धातु यदित्वात् नुमागमो भवति। नकारस्य अनुस्वारे परसवर्णे इयंकारो भवति। खंज इति धातुः धातोः लटिति पिषपि खंजति खंजतः खंजन्ति खंजसि खंजतः खंजत खंजामि खंजावः खंजामः। लिटि चखंज चखंजतुः चखंजुः चखंजिथ चखंजथुः चखंज चखंज चखंजिव चखंजिम। लुटि खंजिता खंजितारौ खंजितारः खंजितासि खंजितास्थः खंजितास्थ खंजितास्मि खंजिताश्वः खंजितास्मः। लृटि खंजिष्यति खंजिष्यतः खंजिष्यन्ति खंजिष्यसि खंजिष्यतः खंजिष्यतः खंजिष्यामि खंजिष्यावः खंजिष्यामः। लोटि खंजतु खंजतात् खंजतां खंजन्तु खंज खंजतात् खंजतं खंजत खंजानि खंजाव खंजाम। लङि अखंजत अखंजताम अखंजन अखंजः अखंजतम अखंजत अखंजम अखंजाव अखंजाम। विधिलिङि खंजेत खंजेताम खंजेयुः खंजेः खंजेतम खंजेत खंजेयम खंजेव खंजेम। आशीर्लिङि खंज्यात् खंज्यास्तां खंज्यासु खंज्याः खंज्यास्तं खंज्यास्त खंज्यासं खंज्यास्व खंज्यास्म। लुङि अखंजीत अखंजिष्टाम अखंजिषु अखंजीः अखंजिष्टम अखंजिष्ट अखंजिषम अखंजिष्व अखंजिष्म। लृङि अखंजिष्यत् अखंजिष्यताम अखंजिष्यन् अखंजिष्यः अखंजिष्यतम अखंजिष्यत अखंजिष्यम अखंजिष्याव अखंजिष्याम। एज्रि कंपने कंपने अर्थे एज धातु वर्तते रटिदित्। पूर्वम् अपि अयं धातुः आत्मनेपदिषु गतः तत्र दीप्त्यर्थकः उक्तः। अत्र परस्मैपदिषु कंपनार्थकः वर्तते। एज धातोः लटि रूपाणि एजति एजतः एजन्ति एजसि एजतः एजथ एजामि एजावः एजामः। लिटि इजादेश्च गुरुमतो नृच्छः इति
इजादित्वात् गुरुमत्वाच्च आम भवति। आमि क्रिलिट् भूलिट् अस्लिट् इति त्रयाणाम् अनुप्रयोगो भवति। क्रिलिट् इत्यनुप्रयोगे एजाञ्चकार एजाञ्चक्रतुः एजाञ्चक्रुः एजाञ्चकर्थ एजाञ्चक्रतुः एजाञ्चक्र एजाञ्चकार एजाञ्चकर एजाञ्चक्रिव एजाञ्चक्रिम। भूलिट् इत्यनुप्रयोगे एजाम बभूव इत्यादि। अस्लिट् इत्यनुप्रयोगे एजामास इत्यादि। लुटि एजिता एजितारौ एजितारः एजितासि एजितास्था एजितास्थ एजितास्मि एजितास्मः एजितास्मः। लृटि एजिष्यति एजिष्यतः एजिष्यन्ति एजिष्यसि एजिष्यतः एजिष्यतः एजिष्यामि एजिष्यावः एजिष्यामः। लोटि एजतु एजतात् एजताम् एजन्तु एज एजतात् एजतम् एजत एजानि एजाव एजाम। लङि आडागमे आटश्च इति वृद्धौ आकारस्य एकारस्य च ऐकारे वृद्धौ ऐजत् ऐजताम् ऐजन् ऐजः ऐजतम् ऐजत ऐजम् ऐजाव ऐजाम। विधिलिङि एजेत् एजेताम् एजेयुः एजेः एजेतम् एजेत एजेयम् एजेव एजेम। शीर्लिङि एज्यात् एज्यास्ताम् एज्यासु एज्याः एज्यास्तम् एज्यास्त एज्यासम् एज्यास्व एज्यास्म। लुङि आडागमे वृद्धौ ऐजीत् ऐजिष्टाम् ऐजिषु ऐजीः ऐजिष्टम् ऐजिष्ट ऐजिषम् ऐजिष्व ऐजिष्म। लिङि ऐजिष्यत् ऐजिष्यताम् ऐजिष्यन् ऐजिष्यः ऐजिष्यतम् ऐजिष्यत ऐजिष्यम् ऐजिष्याव ऐजिष्याम। अत्र अद्य अत्रैव भवतु पाठविरामः। ओम शांति शांति शांति।